पुंडरीकाक्ष मंगलाय सनहरि मंगलम भगवान शंभो मंगलम वृषभध्वजा मंगलम पार्वतीनाथ मंगलाय सनहर। हरि ओम ओम पवित्रेश वैष्णव्यो सविपूर्वः पुण्यामित्रेण पवित्रेण षोडश रश्मिभिः तस्ते पवित्रपदे पवित्रपूतसुचित्कामः पुने तच्छकेयमः पवित्रा पवित्रो वा सर्वावस्थां गतोऽपि वा याश्रेत पुण्डरीकाक्षं शुभायादन्तरा शुचिः हस्तप्रसारणं वा तिराचम्यः कीन। ओम केशवाय नमः नारायणाय नमः माधवाय नमः प्रीत हस्तप्रसारणं महा। हरिः ओम अस्य श्री आसन मंत्रस्य मेरुपृष्ठदिशि शुक्लं छन्दा कूर्मो देवता आसनशोधने विनियोगः। पृथिवी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारि मां देवी पवित्रं गुरुजासनं महापृथिवी नमः आधारशक्ति नमः कूर्मासनाय नमः अनंताय पकड़ अनंताय नमः जमीन निचोड़ धरित्रे नमः सर्वोपचारार्थे गन्धापुष्पाणि समर्पयामि नमस्करोमि। शोना पृथिवीनो भवानिक्षुराणि वेशनि गच्छानः सर्मसपर्ताः धरित्रे नमः मंत्रपुष्पाञ्जलिं समर्पयामि। वाम हस्ते बाएं हाथ करेंगे तब तो ऊपर से अवसर पंचते भूता ए भूता भूमि संस्थिता ए भूता विघ्नकर्ता रस्ते नश्यन्तो शिवाज्ञा अपकर्मांत भूतानि पिशाचा सर्वसो दिशा सर्वेषां विरोधेन होम कर्म समारभे। ऐसे करके पूर्व में छोड़ेंगे। ओम पूर्वे प्राचे नमः दक्षिणे अवाचे नमः पश्चिमे प्रतीचे नमः उत्तरे उदीचे नमः ओम अंतरिक्षाय नमः अनंताय नमः। ऐसे भूतानामधिपतयो भिषिकाचा कपर्दिनः ते गागुं सहस्रयोजने वधन्वानि तन्मसिः। ओम अस्त्राय फटः बाएं पैर से लेफ्ट वाले 3 बजे में मारेंगे। ओम होम फट होम फट होम फट। हस्त प्रसारणम महा हाथ धुलेंगे। शुभम करोतु कल्याणम आरोग्यम धन संपदां सर्व कष्ट विनाशाय दीपज्योति नमस्ते। विदुदीपाय नमः सर्वोपचारार्थे गन्धापुष्पाणि समर्पयामि। धूपस्य गंधर्व देवता भ्यो नमः सर्वोपचारार्थे गन्धापुष्पाणि समर्पयामि। हरिः ओम ओम घटस्थ गरुडाय नमः संकष्ट केशवाय नमः रंगसे नमः तमसे नमः सर्वोपचारार्थे गन्धापुष्पाणि समर्पयामि। पांचजन्याय विद्महे पवमानाय धीमहि तन्नो शंखः प्रचोदयात्। हस्ते अक्षरपुष्पाणि आर्याय गणपतिं ध्यायेत्। भगवान गणेश जी का ध्यान करेंगे। भैरवनाथ का ध्यान करेंगे। अंति देवाजत्रानशकराजरसं तनो नाम
बालिकेन मानयति कश्चन ततस्वकः शुभदेकां कान्तेरवासनीमः। ओम सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपते नमः। लक्ष्मीनारायणाभ्यां नमः। उमा महेश्वराभ्यां नमः। पाणिहिण्डगर्भाभ्यां नमः। हजे पुरन्दराभ्यां नमः। माता पितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ऋषिभ्यो नमः। सर्वेभ्यो तीर्थेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। एकनिष्ठा देवता होते श्रीवटभैरवाय नमः। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। वसुदे गंगादेवी नमः। अविघ्नमस्तु सुमुखस्य कदन्तस्य कपिलो गजकर्णक लंबोदर सुदीप्त विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्ष भालचंद्रो गजानन द्वादशेतानि नामानि यावते दुनियादपि विद्यारम्भे गुहाये च परवेशे दीर्घमेतदा संग्रामे संकटस्य वा विघ्नस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अविघ्नसिद्धार्थं पूजितो या सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपते नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्तेषां मङ्गलम् येषामृतस्य भगवान् मङ्गलाय स्तनो हरि तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते गुरस्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय येषामिन्देवलिष्यामो हृदयस्थो जनार्दन। यत्र योगेश्वरा कृष्ण यत्र पार्थो धनुर्धरा तत्र श्रीविजयभूते दुर्वाणीतिर्मतिर्मम। अनन्यासन्ति मा ये जना परिभाषते तेषां नित्ययोगानं योगसेवं वहाव्यं स्मते सकलकल्याणं भाजनमित्रजायते। ऊर्ध्वं तमन्तं नित्यावर्जामि शरणं हरिं सर्वेष्वारम्भकारेषु त्र्यस्त्रिभुवनेश्वरां देवादिशन्तु नः सिद्धिं परमेशान जनार्दन। विश्वेशं माधवं तुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं भुवां गङ्गा भवानी मणिकर्णिकां। वक्रतुण्डमहाकाया सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्ये सर्वदा। विनायकं गुरुर्भानो ब्रह्म विष्णु महेश्वरां सरस्वती प्रणम्यादो सर्वकार्यार्थसिद्धये धर्मकामार्थसिद्धये। ओम सिद्धिबुद्धिसहिताय श्री मन्महागणाधिपतये नमः। पुष्पं समर्पयामि। ओम गन्धेन भूमौ त्रिकोणं खट्कोणं त्रिकोणं पट्टं विधाय तस्योपरिबिन्दं पुष्पासनं आसने पात्रं पात्रे पवित्रकं महागंगे यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी पात्रं सन्निधिं कुरु नमः शिवाय नारायणाय दशराय गंगाय नमः। सर्वोपचारार्थे गंगा पुष्पाणि समर्पयामि। कर्मपात्रं सुसम्पन्नं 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 असुसम्पन्नं महा नमस्करोमि। ओम नमामि गंगे तव पादपङ्कजं सुरासुरैर्वन्द्यदिव्यरूपं भोक्तिं विमुक्तिं च ददासि नित्यं भावानुसारेण सदा नराणां विष्णुपादाब्जम्भोधे गंगा तिरुपतिगामिनी धर्मधर्मेति विख्याति पापं हरि। ओम सामग्रीं सम्प्रोक्ष्य पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वाभूतानि जातिवेदः पुरीमां तन्नो देवीरविष्टया भवन्तु तीर्थे सञ्जुर्भिः सर्वन्तु नः। भगवते सूर्यनारायणाय नमः। हरि ओम ओम कृष्णेन रजसा वर्तमानो निवेशयन्नमतन्मतं च निरञ्जयेन सवितार्थेन देवो जातिभुवनानि पश्यन्नातीन् वाचरावतुर्गुण। ओम सूर्याय नमः। ओम भास्कराय नमः। ओम सवित्रे आदित्याय नमः। अर्घ्यं तयं च समर्पयामि। सत्सुरादो ऐसे करेंगे भगवान सूर्य के लिए चित्रं देवानामोदगादनेकं तस्वित् पुत्रशवर्णशाग्ने हे अपराध्या वा पृथिवी अंतर्जगुं सूर्यात्मा जगत्तदुःखस्य उज्ज्वलपुण्यजम्याकुं लगाएंगे दो नाभों में। ओम ततो देवहितं पुरुषा जुरुजता पश्येम शरदः शतं देवीम शरदः सदवं शृणुयाम शरदः शतं प्रभाम शरदः तन्मदीनाः श्याम शरदः सदं भूषदा सदात। नमस्करोमि भगवते सूर्यनारायणाय नमः। सदा सवित्रमण्डलमध्यवर्ती नारायण सरसजागसिन्नविष्ट येयोर्वान् मकुलकुण्डलवान् किरीटे हारे हिरण्यमय बभूषङ्गचक्रं
कलिंदेशोद्भव कश्यप भूत उत्पन्न रक्तवर्ण भूत सूर्य पूजार्थे मंत्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि नश्यन्तु क्षणां पदे पदे अनेन पूजनेन भवति अर्घदानेन सूर्यनारायण सांगा सपरिवार सयुधाः शुद्धः सवाहनाय प्रियतां नमः। हस्ते जन्मादायः देना हस्ते जन्मादायः संकल्पः। ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमान श्री ब्राह्मणों निवृत्तिप्रदादे श्री श्वेतवाराह कल्पे दैवसुतमनोन्तरे अष्टानि संयुगे कलियुगे कलिपतम जम्बूद्वीपे भागवते वर्तन्ते यत आर्यावर्तान्ध्रप्रदेशे अमुक क्षेत्रे अमुक ग्रामे अमुक जनपदे अमुक निवासिनः अस्मिन् समये हरिद्वार जनपदः दक्षिणमायापुरी क्षेत्रे भागवत्याः गंगातटे विक्रमशके बौद्धावतारे नन्नाम्ये शुभसंवत्सरे सूर्यनारायण दक्षिणायने मासानामासे उत्तमे मासे धनस्वर्गपौषमासे शुक्लपक्षे शुक्लः द्वितीयां शुभतिथ वासरे वासरस्तु रविवासरायां ग्रहे नक्षत्रतिथमुहूर्तवेलायां गोत्रः भरद्वाज गोत्रोत्पन्नस्य श्रीमान् हिमांशुः मकर राशि जनतस्य तथा च जिलकार गोत्रोत्पन्नस्य श्रीमान् सुधाकर अरुणगिरिः कुंभ राशि जनतस्य तथा च श्रीमान् संध्या पशुकुलवेतिः नगुण गोत्रोत्पन्नस्य सिंहराशि जनतस्य तथा च नगुणगोत्रोत्पन्नस्य फणीन्द्र पशुकुलेतिः तुलाराशि जनतस्य तथा च मंथोजी गोत्रोत्पन्नस्य श्रीनिवासगे वृषभराशि जनतस्य तथा च विप्रलसा गोत्रोत्पन्नस्य सासमलनामः तस्य वृषभराशि जनतस्य श्रीवास गोत्रोत्पन्नस्य श्रीवत्स गोत्रोत्पन्नस्य कुमार नरसिंहः सिंहराशि जनतस्य गिरधगोज गोत्रोत्पन्नस्य श्रीमान् अपूर्व चक्रवर्तिः कर्कराशि जनतस्य जनतस्य यजमानस्य जलपत्रिकां लग्ने चतो सप्तम अष्टम द्वादश स्थानि कुरुर्ग्रह यजमानस्य जन्मकुण्डल्यां विंशोत्तरी महादशा मध्ये अमुक ग्रह महादशा अमुक ग्रह अंतर्दशा अमुक ग्रह पटंतरदशा अमुक ग्रह सूक्ष्मदशा सूर्यादि नवग्रह सुप्रपराधर्थम अशुफल निवारणार्थम तथा च अप्राप्त लक्ष्मी प्राप्त्यर्थम अप्राप्त लक्ष्मी दीर्घकाल संरक्षणार्थम राजद्वारे सभायामः तथा च व्यापारिक प्रतिष्ठाने यथा स्थाने सकल कामना सिद्ध्यर्थम आयुर्वेदिक आदि भौतिक आध्यात्मिक तापत्रय निवारणार्थम कायिक वाचिक मानसिक सांसर्गिक श्रवणार्थम परकीर्त यंत्र मंत्र तंत्र उच्चाटन समस्त दोष निवृत्त पूर्वकम श्री बटुक भैरव देवता प्रसन्नार्थे ह्रीं बम बटुक भैरवाय नमः स्वाहा इति मंत्रेण तथा च बटुक भैरवीश्वराय होमं च अहं करिष्ये तत्रादो निर्विघ्नतया सिद्धये गणेशां विग्रहो वरुण अग्नि आह्वान स्थापन पूजनं च अहं करिष्ये। ओम जागतो दूरमुदितिरेवं चतुर्दशतथे वेदे दूरङ्गमं ज्योतिका ज्योतिरे अन्तन्मे मनः शिवसङ्कल्पस्तु तथा च प्रतिनिधिभूतोऽहं श्रीमान् कार्तिकीय ढौण्ड्याल द्वारा समस्त यजमानस्य प्रतिनिधिभूतोऽहं होमं च अहं करिष्ये। हरि ओम गणपतिं ध्यायेत। भगवान गणेश जी गौरी जी का ध्यान करेंगे। ओम गणानां त्वा गणपति गुंगवामहे प्रियाणां त्वा प्रियपति गुंगवामहे निधीनां त्वा निधिपति गुंगवामहे वसो मम आहम जानि गर्भधमा तुम जासि गर्भधम्मा अम्बे अम्बिके अम्बालिके नमाने कल्चन तज्जुगः सुभद्रिकां कान्ते दवासने मह
ओम सिद्धिबुद्धिसहिताय श्री मनमहागणाधिपते नमः। ध्यानम् आवाहनम् आसनं समर्पयामि। ओम तत्वाजाय ब्रह्मणा वन्दमानसता साहिमानो हविर्विहेजमानो वरुणिः बोधर्षुं समान आयुः परमोक्यपाम्बते वरुणाय नमः। ध्यानम् आसनं समर्पयामि। ओंकार बिंदु संयुक्तं नित्यं जयन्ति विना कामदं मुहूर्तं चैव। ओंकाराय नमो नमः। प्रणवाय नमः। प्रणवम् आवमितवयामि पूजयामि। सर्वोपचारार्थे गन्धापुष्पाणि समर्पयामि। श्रीलक्ष्मी चित्रमेधा स्वाहा प्रज्ञा सरस्वती मंगलेषु प्रपूजन्ते सप्तेता घृतमातृका क्रियादि शब्द घृतमातृका देवता भ्यो नमः। ध्यानार्थी आवनार्थी आसनार्थी सर्वोपचारार्थी गन्धापुष्पाणि समर्पयामि। गौरी पद्मा सचीमीधा सावित्री विजयी जया देवी सेना सुधा स्वाहा मात्र लोकमात्रा इष्टि पुष्टि सुधा तुष्टि आत्मना कुलदेवता गणेश सेना जगा हेतु विदुबुध षोडश गौर्यादि षोडश मातृका देवता भ्यो नमः। ध्यानम् आह्वानम् आसनं समर्पयामि। ओम हरि ओम ओम ब्रह्मा मुरारे त्रिपुरांतकारे भानु शशि भूमि सुता वधुस्ता गुरु शुक्रा शनि राहु केतवा सर्वे ग्रह शांतिकरा भवन्तु। सूर्यादि नवग्रह देवता भ्यो नमः। ध्यानम् आह्वानम् आसनं समर्पयामि। ओम मनो ज्योतिर्जुकतामादश गृहविजगमिमं तनो त्वरितं जिहुंरात विश्वे देवास्यमादयन्ताम्। ओम प्रतिष्ठः यः चलानिगे हरि ओम ओम पादयो पाद्यं जलं समर्पयामि। हस्तयो अर्घ्यं जलं समर्पयामि। सर्वांगे स्नानीयं जलं समर्पयामि। युवासुवास परिवीत आगातो श्रियान् भोजयमाना तं धीरा च कवयोन्नयन् स्वाध्यो मनसा देवयन्तः। वस्त्रं समर्पयामि। जुगातो ज्योतिका सर्वरुणमातत्वः वासो अग्निविस्वरूपगुं तं वसविभावसुः। उपवस्त्रं वस्त्रं समर्पयामि। वस्त्रान्ते आत्मीयं जलं समर्पयामि। ओम यज्ञो भवीतं परमं पवित्रं प्रजापतिसेदं पुरुषात् आयुष्यमग्रं वर्धमन्तु शुभ्रं। यज्ञो भवीतं बलमस्तेजः यज्ञोदीतं समर्पयामि। ब्रह्मजिज्ञानं प्रथमं पुरुषात् श्रीमतः सुरतो वीणावः सुभद्रया उपमाश्रिष्टाः सतसजोनि वसतस्य विवः। उपास्मे गायता नरः पवमानयेन्दवे अभिजीवान् यक्षते शीतवासो तन्त्राणां लज्जयशान्तिं पर्यच्छनुपश्रान्ते आत्मीयं जलं समर्पयामि। ओम त्वां गन्धर्वाकन स्वाम इंद्र स्वाम देवते त्वामोकते सोमो राजा विद्वानक्षमादमुक्तदा अखण्डमे मदन्ते हो प्रियधोकदा अशोकविद्भानवित्रानविषयमदे जोजान विन्द्रति हरि ओकदीः प्रतिनोदन्तुपतिः पशुवरिः अश्वयुव सद्विषः पारिष्णवः। ओम भूर्भुवस्सुतगे शान्तिकाभ्याम् आयदेवता धूर्मापामते वरुणाय नमः। सर्वोपचारार्थे गन्धापुष्पाणि समर्पयामि। रूपं दीपं दर्शयामि। हस्तप्रसान्नपूर्वकं महा नैवेद्यं निवेदयामि। ओम नाभ्यासीदन्तरिजगुं कृष्णद्योः समवर्तुतपस्या भूमिदिशा रोद्राजा लोकान् कल्पयन्न नैवेद्यं निवेदयामि। प्राणाय स्वपानाय स्वाभ्यानाय सुपुष्पमानाय स्वाहा। मध्ये मध्ये पानीयमुद्रापोष्णं हस्तप्रसालम् उपसालम् आत्मीयं जलं समर्पयामि। अगुं सुनाते अगुं सुदुरन्दते भुवतितः इदं फलं मया देव स्थापितं प्रदर्शवासेन मे सफलावासे भवे जन्मनि जन्मनि फलं फलान्ते आत्मीयं तामूलं कुङ्गिवलं जलं समर्पयामि। साद्गुणार्थे जलदक्षिणां समर्पयामि। नमस्करोमि। नमो गणेभ्यो गणपतिवेशवो नमो नमो भ्रातृभ्यो भ्रातृपतिवेशवो नमो नमो गतेभ्यो गच्छपतिवेशवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमः। श्री लक्ष्मीनां बहोरात्रे पार्श्वे नक्षत्राणि रूपविष्णो व्याक्तं मैष्णनिघाणां मयिघाणः सर्वलोकं मयिघाणः। ओम भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः। प्रार्थनापूर्वकं पुष्पं समर्पयामि। ओम विशेषार्घ्यं महा। ओम रक्ष रक्ष गणाध्यक्ष रक्ष त्रिलोक रक्षक भक्तानामभयं कृत्वा त्राता भवानमाधुर्यमाधुर्गृभा सिन्धुक्षाणमाता कर्जा पर्वो वर्धस्तं वरं देहि वांसं वांसादिकम् अनेन सफलार्घ्येण फलदोस्तु सदा मम। गं गणपते नमः। गौरी नमः। विशेषार्घ्यं समर्पयामि। नमस्करोमि। ओम विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धाय नागाननाय श्रुतियाज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। श्री स्वयं सुकृतनां भवनेश्वलक्ष्मी पापात्मनां कीर्तिधियां हृदये सुबुद्धि सरदा सतां कुलजनं पर्वस्य लज्जा तां त्वां दास परपालयति विश्वं
गणेश पूजनेन कर्म यन्यूनमधिकं कृतं तेन सर्वेण सर्वात्मा प्रसन्नोऽस्तु सदा मम गणेशाम्बिकाभ्यां नमः प्रार्थनापूर्वकं पुष्पं समर्पयामि। हरिः ओम पाशपाणि नमस्तुभ्यं पद्मने जीवनायक यावत् होम समाप्ति तावत् त्वं हिस्रो भव ध्येय सदा ओम ध्येयं सदा करे भवग् नमवेष्टिदोऽहं तीर्थास्पदं श्रीविरञ्जनुतं शरण्यं वर्धत्यहं प्रणतपाद भवानि गौतं वन्दे महापुरुषं स्वः प्रज्ञा सरस्यमानले सुवर्भुजन्ति सप्रेता गतमातृकां ब्रह्माणि कमले दशवदना माहेश्वरी लीलया कौमारी वृद्धात्मकरी चक्रायुधा वैष्णवी वाराही गणगोर्गुर्मुखी तेन्द्रभद्रायुधा चामुण्डा गणनाथ रौद्रसहिता रक्षन्तु नो मातरः ॐ जपा कुंसङ्कासं काशिपेयं महादुतिं तमोऽभिसर पापग्नं प्रणतोऽस्मि दिवाकरं धृतिसङ्गतुषाराभं शिरोधारणवसम्भवं नमामि सदनं सोमं समर्पकरभूषणं धरणीगर्भसम्भूतं विद्युत्कान्ति समाप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं प्रियङ्गुकलकाश्यामं रूपेण पठितमं बुधं शुभशुभगुणोपेतं तं बुद्धं प्रणमाम्यहं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिमुकुन्दमृणालवं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रविमागजं छायामार्दण्डसम्भूतं तं नमामि शनेश्वरम् अर्धकाय महावीरा चन्द्रादित्यविवर्धनां सिंहागरसम्भूतं तं राहुं प्रणमाम्यहं ब्रह्मा मुरारे श्रवरान्ध्रकारे भानो शशि भूमिसुता बुधश्च गुरुश्च शुक्र शनिराहु केतवः सर्वे ग्रह शान्तिकरा भवन्तु सूर्यं सौर्यमथेन्दुरुचिपदं सर्वमङ्गलं मङ्गलं सद्बुद्धिं च बुधो गुरुः गुरुतां शुक्राशुकाशं शनिं राहुर्बाहुबलं करसुतं केतुकुलस्योन्नतिं नित्यं विग्रहा भवन्तमपि श्रवानुकूलाग्रह मन्त्रपुष्पाञ्जलिं समर्पयामि। अनेन पूजनेन गणेशाम्बिकापीठस्दीप्तः सूर्यादिनवग्रहमण्डलदेवतावरुणदेवता साङ्गा सपर्वारा सहिताः प्रकाशवाहनाय प्रियतां नमः। हरिः ओम ओम अग्निनारायण भगवान का ध्यान करेंगे। हरिः ओम ओम अग्निं दूतं ददे हविर्वाहा आसादयादियः अग्निं पुरुषम्पन्ति जातवेदं दासनं पूर्णपरिमलं सम्पदं विश्वतोमुखं महा। भगवते अग्निनारायणाय नमः। ध्यानार्थे अवनार्थे आसनार्थे पुष्पासनं समर्पयामि। हरिः ओम ओम अग्निं दूतं पुरो ददे हविर्वाहा मुपुर्वेति वासादयादियः
दूतं पुरोदरे हवेवाह उभे देवासा दयादियः नारायणाय नमः ध्यानार्थ यावनार्थिः ओम समर्पयामि ओम मनोजोतकथामादशं दिनवज्जगमिमं तनो त्वरितं यजगुं सुनतहातो विश्वे देवा शिहमादयन्ताम् ओम प्रतिष्ठः ओम भूर्भुवः नारायणाय नमः यह गच्छेयतिष्ठ सुप्रतिष्ठामृतः सर्वोपचारार्थे गन्धापुष्पाणि समर्पयामि सर्वदा खण्डखाद्यानि दधीक्षीकृतानि च हरिं भक्ष्यभोजनं च नैवेद्यं प्रतिगृह्यतामः इदं फलं मया देव सभुक्त्वातीव सकलावासी भवेत् जन्मनि जन्मभि फलं फलान्ति आश्रियं दलं समर्पयामि नमस्करोमि अग्निं दोतं पुरोदरे हविवाहं देवा आसादयादियः भवति नारायणाय नमः मन्त्रपुष्पाञ्जलिं समर्पयामि हरिः ओम ओम हरि ओम ओम प्रजापते स्वाहा इदं प्रजापते इदं नमः ओम इंद्राय स्वाहा इदं इंद्राय इदं नमः ओम सोमाय स्वाहा इदं सोमाय इदं नमः ओम भू स्वाहा इदं अग्ने नमः ओम भुव स्वाहा इदं वायवे नमः ओम सुः स्वाहा इदं सूर्याय इदं नमः हरिः ओम ओम पुष्प लेके भैरवनाथ का ध्यान करेंगे। ओम कर कल्पाद कुंडली दंडपाण्य स्त्रिंडबिल्ली व्यालय ज्ञोवेदी कतो समय से पर्याद विघ्न विषेद हेतुर जय बड़ुनाथा सिद्धा साधका नाम बम बटुका उदाहरण कुरु स्वाहा ओम बटुक भैरवाय नमः यनं पुष्पं समर्पयामि सर्वोपचारार्थी गंधा पुष्पाणि समर्पयामि कर्तु समय सपर्याद विघ्न विच्छेद हेतु यद बड़ुनाथा सिद्धा साधकानां ओम भैरव भूतनाथश्च भूतात्मा भूतभावना क्षेत्रज्ञा क्षेत्रपालश्च क्षेत्रजा क्षेत्रो विराट स्वाहा शमशानवासी मांसासी कर्मराशि स्वान्तका रक्तपापानवा सिद्धा सिद्धा सिद्ध सेविता स्वाहा कंकाला कामसमनः कालकाष्ठातनु कवि त्रिनेत्रो भव नेत्रश्च तथा पिंगलोचना स्वाहा शूलपाणि खड्गपाणि कंकारी धूम्रलोचना अभीरुर्भैरव भूतयोगिनीपति स्वाहा धनहारी च धनवान् प्रतिभावान् नागहारो नागपाशो व्युमुखे कपाल भिट्ट स्वाहा काला कपाल माली च कमनीय कला निधि त्रिलोचनो ज्वलन्नेत्र स्त्रिशिखी च त्रिलोकभा स्वाहा त्रिनेत्रयोटिम्भा शांता समजना प्रिया बटको वो वेशश्च खड्गाङ्कुरधारक स्वाहा भूताध्यक्ष पशुपति भिक्षुका परिचारका धूर्तो दिगंबर असुर हरणा पांडुलोचना स्वाहा प्रशांतः शांता शुद्ध शंकर प्रिय बांधव अष्टमूर्ति निधि सष्टा ज्ञान जसुस्तपो मया स्वाहा अष्टाधारा सदाधारा सर्वयुक्ता शिखी सखा भूद्रो भूद्राधीशो भूपति भुक्तात्मजा स्वाहा कंकालधारी मुंडी च नागयज्ञोपवीत काजरंभिणो मोहनस्तंभि मरणाशुभणस्तुतः स्वाहा शुद्धो नीलांजना प्रख्यो पद्यामुंड घोषिता पल भुग बलि भुंगनाथो बालो बाल पराक्रमा स्वाहा सर्वावतारणो दुर्गो भयं भैरव कीर्तना स्वाहा एकादश सहस्रं तु पुरस्सृणवचते यस्य संध्यां पठति संवत्सरमसंदृता स्वाहा ससिद्धिमापन्यादिष्टं दुर्लभोचमानव षड्मासं भूमिकामस्य दुरिता प्रभन्महीं स्वाहा
राजशत्रुविनाशार्थं पठनमासादितं यदि रात्रौ जपते दिविनाशे सर्वशत्रुतान् स्वाहा जपेन मास्त्रवर्त्य राजनां वसुमानयेत दधार्थे च सुधार्थे च दार्थे च मानवा स्वाहा पठेन मात्रं दिवि वारनेकं धारणे धनं पुत्रं साधारणं प्रज्ञादन संचया स्वाहा रोगी रोगात् परमुच्येत बद्धो मोचते बन्धनान् भीतो भयात् परमुच्येत दिवि संचयन संचया स्वाहा निगडेस्यापि योगबद्धः कारग्रह निपाता शृङ्खलान् बन्धनः प्राप्तः पठेत देवानिशं स्वाहा यन्यानं समयति कामास्तान् प्राप्नोदेशितम् अप्रदस्यामिदं गुह्यं न देयं यस्य कस्यचित् स्वाहा सुकुलीनाय शान्ताय ऋजवेदं वर्जते दत्यादिश्रमिदं कुण्डं सर्वकामफलप्रदम् इति स्तोत्रं सुदेवी नवशतमोत्तमं स्वाहा सन्तोषं परं प्राप्य भैरवस्य महात्मना भैरवस्य प्रसन्नभूत् सर्वलोकमहेश्वरी स्वाहा भैरवस्तु प्रभूतो सर्वगा परमेश्वराज्यापया भक्त्या सदा सर्वेश्वरीं स्वाहा अनेन होमेन श्री रुद्रमल्लेश्वर पार्वती सम्मादे पटुक भैरवेश्वर उत्पाठं सम्पूर्णं यथां नमः हरि ओम ओम इष्टदेवताभ्यो नमः स्वाहा ओम कुलदेवताभ्यो नमः स्वाहा ओम ग्राम देवताभ्यो नमः स्वाहा ओम स्थान देवताभ्यो नमः स्वाहा ओम वास्तुदेवताभ्यो नमः स्वाहा ओम गंगादेवी नमः स्वाहा ओम श्रीं बम बटुक भैरवाय नमः स्वाहा ओम श्रीं बम बटुक भैरवाय नमः स्वाहा ओम श्रीं बम बटुक भैरवाय नमः स्वाहा ओम ह्रीं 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 बम बटुक भैरवाय नमः स्वाहा भैरवाय नमः स्वाहा ओम ह्रीं बम बटुक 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 भैरवाय नमः स्वाहा हरिण ह्रीं ह्रीं बटुक भैरवाय प्रियतां नमः ओम अग्निः उत्तरपूजनाढे गन्धावृत्पाणि समर्पयामि ओम अग्निष्टकृते स्वाहा समर्पयामि ओम
समर्पयामि। ओम ऊर्धानन्दिवो अरतिं प्रतिदां वैश्वानरमितादातमग्निं सदिगुं तं राजवसतिं जनानावासन्नापात्रं जनयन्त देवाः। जय काली हरि घोरा जय
चंद्रदेवे नमः आरतिकं समर्पयामि। आगमदेशं तोयं भ्रामितं देवपर्यन्तं मनुष्याणां सर्वं पापं विमोचतु। आरतिकं समर्पयामि। पंडित जी, जो संकल्प है ना वो एक बार और ले दो। उसमें ना ऑडियो नहीं आई थी पहले, ना रिकॉर्ड नहीं कर रहा था ऑडियो। आप ही ले लो। हरि ओम। संकल्प शुरू करूं? हाँ जी। ओम विष्णु श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमान श्री ब्राह्मणों निरागेश्वरी द्वारा सर्वे संयुगे कलिगे कलिपटम शरणे जम्बूदीपे भारतवर्षे भरखंडितार्यावर्तांतर्गते क्षेत्रे अमुक अमुक राज्ये अमुक अमुक क्षेत्रे अमुक अमुक ग्रामे अमुक अमुक जनपदे अस्मिन् समये हरिद्वार जनपद भागीरथ्याः गंगातटे विक्रमशके बौद्धावतारे नन्नाम्ने तु संवत्सरे सूर्यनारायण दक्षिणायने मासानामासे उत्तमे मासे दशार्घ पौष मासे शुक्लपक्षे द्वितीयां शुभदुध रविवासतायां ग्रह नक्षत्रवेलायां राजमानस्य भारद्वाज गोत्पन्नस्य हिमांशु मकर राशि जनतस्य तथा जलकरा गोत्पन्नस्य श्रीमान सुधाकर अरुणगिरी कुंभ राशि जनतस्य तथा नकुल गोत्रस्य संध्या पशुपते तिथि सिंह राशि जनतस्य तथा नकुल गोत्रस्य फणीन्द्र पशुबुलेतिः तुला राशि जनतस्य मंथोजी उत्पन्नस्य श्रीनिवासके वृषभ राशि जनतस्य विप्रलास गोत्पन्नस्य सरसमलः वृषभ राशि जनतस्य श्रीवात्स गोत्पन्नस्य कुमार नरसिंहन नरसिंहन सिंह राशि जनतस्य ऋतुकौशिक गोत्पन्नस्य अपूर्व चक्रवर्ती कर्क राशि जनतस्य यजमानस्य जन्मकुंडल्यां लग्ने चतो सप्तम अष्टम द्वादश स्थाने कुरुग्रह तथा यजमानस्य जन्मकुंडल्यां त्रिंशोत्तरी महादशा मध्ये अमुकरा महादशा अमुकरा अंतर्दशा अमुकरः कर्तन्द्रदशा अमुकरा सूक्ष्मदशा सूर्यादि नवग्रह शुभ फल प्राप्त्यर्थम अशुभ फल निवारणार्थम अपराध लक्ष्मी प्राप्त्यर्थम प्राप्त लक्ष्मी चिरकाल संरक्षणार्थम राजद्वारे सभायामः व्यापारिक प्रतिष्ठाने अमुक अमुक क्षेत्रे सांगोपांग मन सिद्धफल प्राप्त्यर्थम आदिदैविक आदि भौतिक आध्यात्मिक तापत्रय निवारणार्थम परकीर्त यंत्र मंत्र तंत्र उच्चाटन समस्त दोष निवृत्त पूर्वकम निर्दीर्घायु पुष्टि धन धान्य समृद्धि हेतवे तथा गृहे अक्षय सद् प्राप्ति हेतवे सकल कामना सिद्ध्यर्थम श्री बटुक भैरव देवता प्रसन्नार्थे बटुदेवता प्रसन्नार्थे ओम ह्रीं बम बटुक भैरवाय नमः इति मंत्रेण होमं तथा बटुक भैरव द्वारा होमं च अहं करिष्ये तत्रादो निर्विघ्नतया सिद्धये गणेशांबिका वरुण ओंकार महालक्ष्मी गौर्यादि षोडश मातृका सूर्यादि नवग्रहमंडल देवता पूजन पूर्वकम महा अग्नि आह्वान स्थापन पूजनं च होमं च अहं करिष्ये ओम जजागतो दूरमुदेति देवन्त दुर्गुदेवेति दूरंगमंजोदिका ज्योतिरे कंतन्मे मनः शिव संकल्पमस्तु सत्या संत यजमानस्य कामः। संकल्पः ओम पूर्वोत्तर ग्रहगुण विशेषणे विशिष्टायां भारद्वाज गुरुपन्नस्य हिमांशु मकर राशि जनतस्य तथा च श्रीमान सुधाकर अरुणगिरि जिनकार गुरुपन्नस्य कुंभ राशि जनतस्य संध्या पशुपुलेति
नकुल गोत्रस्य सिंह राशि जनकस्य फणीन्द्र पशुबलेति नकुल गोत्रस्य तुला राशि जनकस्य श्रीनिवास के मनफौजी गोत्रस्य वृषभ राशि जनकस्य राजमल विप्रलास गोत्रस्य वृषभ राशि जनकस्य कुमार नरसिंहन्ना श्रीवास गोत्रस्य सिंह राशि जनकस्य अपूर्व चक्रवर्ती वृत्तिकौशिक कर्क राशि जनकस्य श्रुति स्मृति प्राणोक्त पुण्य फल प्राप्त्यर्थम श्री बटुक भैरव देवता प्रसन्नार्थे कृपा प्राप्ति हेतवे भारद्वाज गुरु उत्पन्न सोहन चंद्र शर्मण कार्तिक शर्मण कर्म दक्षिणा होम दक्षिणा पिता सत्या परमितम दातुमहम उत्सृजे मंत्रार्था सबला संभो पूर्णा ओम यान्तु देवगणा सर्वे पूजा मानका इष्ट कामा समुद्रागमनाय गच्छाने परमेश्वर गणेश लक्ष्मी यजमानों के घर में सदा वास करे। बटुक भैरवनाथ अपनी कृपा बनाए रखे। अन्य देवी देवता जिनका हमने आह्वान किया था प्रसन्न होकर के अपने दर्शन को प्रस्थान करे। कालांतर में जब भी यजमानों के घर में शुभ कार्य हो अवश्य पधारे। आंतो देवगणा सर्वे पूजा माधमान का इसका मधुराग मनाए गच्छा सुरक्षित स्वस्थानी सकराय। जब तो सिद्ध लगा जमीन से पूजा को सिद्ध लगा ओम सकराय। पंडित जी इसकी जो ये भस्म बचेगी ना ये कितना टाइम लगेगा इसको मतलब ठंडा होने में? थोड़ी देर घूम लो आप तब तक जल जाएगा। ऊपर का ले जाना आप है ना नीचे कभी इसमें गंगा जल डाल के इधर कर देंगे। असल में क्या है ना फिर मैं सोच रहा था इसको जो ये जो भस्म है ना जो ये है जो जिन्होंने करवाई है उनको भिजवाना है। हाँ भिजवा देंगे। इसको क्या करें जब जल जाएगा ना थोड़ी देर में जल जाएगा ये तो इसको निकाल करके ना पानी से ठंडा करके तो इसको एक पैकेट में डाल देंगे पन्नी में। तो घर जाके उसको पीस करके छोटी छोटी पूड़ियाँ बना करके फिर कर देंगे।